इदानीं भवद्भिः व्यक्तिविवेकः पठ्यते। व्यक्तिविवेकस्य तृतीयः श्लोकः भवद्भिः पठितः। इदानीं चतुर्थः श्लोकः पठ्यताम्। यस्मिन् श्लोके महिमभट्टस्य यशोलाभाय त्वरा शीघ्रता अवलोक्यते। श्लोकः अस्ति सहसा यशोभिसर्तुं समुद्यता दृष्टदर्पणा ममधिः स्वालंकारविकल्प प्रकल्पने वेत्ति कथमिवावद्यं स्वालंकारविकल्प प्रकल्पने वेत्ति कथमिवावद्यम्। अस्मिन् पद्ये प्रथमं पदम् अस्ति सहसा। सहसा इति अव्ययपदं वर्तते। अस्य अर्थः भवति अतर्कितं, निर्विचारं। यथा कश्चित् वदति स सहसा करोति, सहसा विदधीत न क्रियां, सहसा विचारं विना किमपि कार्यं न कर्तव्यम्। अतर्कितं तु सहसा इति अमरकोशे वर्तते। सहसा शब्दस्य अर्थः वर्तते अतर्कितं, विना विचारं, विचारम् अकृत्वा एव इति एकः अर्थः वर्तते। सहस इति सकारान्तः अपि शब्दः वर्तते। तस्य अर्थः भवति सह शब्दस्य अर्थः भवति बलं, पद्धतिः, मार्गश्च। तो सकारांत सहज शब्दस्य तृतीयायाः एकवचने सहसा इति भवितुम् अर्हति। तर्हि सहसा शब्दस्य अर्थः भविष्यति बलेन, मार्गेण वा। यदि सहसा शब्दः अव्ययं वर्तते तदा तस्य अर्थः वर्तते निर्विचारम्। यशः, तो यश शब्दः अस्ति, यशः यशसि यशांसि। तो यशः इति कर्म वर्तते। द्वितीयायाः एकवचनम् अस्ति। अभिसर्तुम् इति तुमुन् प्रत्ययान्तं पदम् अस्ति। अभि उपसर्गः वर्तते, श्री धातुः अस्ति, तुमुन् प्रत्ययः वर्तते। अभिसर्तुम् अस्य अर्थः एकः वर्तते, प्राप्तुम्, अभितः प्राप्तुं, सम्मुखे प्राप्तुं, प्राप्तुम् इत्यर्थः एकः। अभिसर्तुम् इत्यस्य अपरः अर्थः भवति अभिसारं कर्तुम्। अभिसारः भवति, अभिसारिका एका नायिका भवति, सा भवद्भिः साहित्यदर्पणे पठिता तृतीये परिच्छेदे। सा कृष्णपक्षरात्रौ कृष्णवर्णं वसनं धारयित्वा स्वप्रियं प्रति गच्छति। एवं प्रच्छन्न रूपेण
तस्याः स्वप्रियस्य समीपे गमनम् अभिसारः कथ्यते। तो अभिसर्तुम् अभिसारं कर्तुम् इत्यर्थः और प्राप्तुम् इत्यर्थः अपि भवति। समुद्यता दृष्ट समुद्यता सम्यक् उद्यता वर्तते, तत्परा वर्तते इति अर्थः वर्तते। सम उपसर्गः वर्तते, तत्र ततः उद उपसर्गः वर्तते। तर्हि समुद्यता इति पदं सिद्ध्यति। पुनः पदं वर्तते अदृष्टदर्पणा। समुद्यता पदं प्रथमायाः एकवचनं वर्तते। अदृष्टदर्पणा इदं समस्तं पदम् अस्ति। अत्र पूर्वं बहुव्रीहि समासः कर्तव्यः। दृष्टः दर्पणः यया सा। दर्पण शब्दस्य अर्थः भवति आदर्शः। ऐनक ऐना इति कथ्यते भाषायां। दर्पण शब्दस्य अत्र अपरः अर्थः वर्तते हृदय दर्पण नामकः ग्रन्थः। अयं ग्रन्थः भट्टनायकेन रचितः। दर्पण शब्दः नामैकदेशग्रहणेन नामग्रहणं भवति इति रीत्या हृदय दर्पण ग्रन्थस्य बोधकः वर्तते। दर्पण शब्दस्य लोकप्रसिद्धः अर्थः वर्तते एव आदर्शः। यत्र भवद्भिः स्वमुखं भूयो भूयः दृश्यते कि मम मुखं कीदृशं वर्तते। तो दृष्टः दर्पणः यया सा दृष्टदर्पणा और न दृष्टदर्पणा अदृष्टदर्पणा। तो पूर्वं बहुव्रीहि समासः। ततः नै तत्पुरुषः कर्तव्यः। मम इति जानन्ति अस्मत् शब्दस्य रूपं वर्तते षष्ठीकवचने धीः। तो धी शब्दः वर्तते अस्याः धियः। अस्य धी शब्दस्य रूपं कीदृशं भवति? आम सम्यक् उच्यते धीः धियो धियः। तो धीः इति प्रथमायाः एकवचनं वर्तते। धीः इति शब्दः पुल्लिङ्गः अस्ति अथवा नहीं पुल्लिङ्गः नास्ति, सम्यक् उच्यते भवद्भिः स्त्रीलिङ्गः वर्तते। अग्रे अस्ति स्वालङ्कार विकल्प प्रकल्पने। अत्र स्वपदं वर्तते। तर्हि स्वा शब्दः यत्र वर्तते तो स्वस्याः अलङ्कारः स्वालङ्कारः। अत्र अलङ्कार शब्दस्यापि द्वौ अर्थौ स्तः। अलङ्कार शब्देन अलङ्कार ग्रन्थः। यस्मिन् काव्यशास्त्री तत्त्वानां विचारः भवति स ग्रन्थः अलङ्कार ग्रन्थः उच्यते। यथा काव्यप्रकाशः। एवं पठ्यमानः अयं व्यक्तिविवेकः यः वर्तते
स व्यक्तिविवेकः अपि अलङ्कारग्रन्थः अस्ति। अलंकार शब्दस्य लोकप्रसिद्धः अर्थः वर्तते आभूषणं, यथा कुण्डलं, कटकं, नूपुरं। लोकप्रसिद्धः अर्थः। विकल्प शब्दस्य अर्थः अत्र विचारः वर्तते। विकल्प शब्दस्य दर्शन प्रसिद्धः अर्थः वर्तते शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। यस्य अर्थस्य बाह्यजगति सत्ता न भवति, केवलं यः अर्थः बुद्धौ एव शब्दज्ञानात् उत्पतति, शब्दज्ञानात् उत्पद्यते सोऽर्थः विकल्पः उच्यते। यथा शशशृङ्गं केनापि उच्यते। शशस्य शृङ्गं, खरगोश का सींग। तर्हि शशस्य शृङ्गं बाह्य जगति कुत्रापि न उपलभ्यते। बुद्धौ एव प्रतीयते एकः शशः अस्ति, तस्य शृङ्गं वर्तते। बुद्धि में ही प्रतीत होता है कि बुद्धि में ही वो अर्थ उत्पन्न होता है कि खरगोश है और उसके दो सींग हैं। तो विकल्प शब्दस्य अर्थः दार्शनिकः वर्तते। तर्हि विकल्प शब्दस्य अत्र वस्तुशून्यता, बाह्यार्थसत्ताहीनः अर्थः, बौद्धः एव अर्थः अत्र कर्तुं न शक्यते। तर्हि विकल्प शब्दस्य विचारः कर्तव्यः। सविचार रूपः अर्थः अत्र समीचीनः भवति। विचारः, विमर्शः। तो विचाराः अर्थाः, तो विकल्पाः ये सन्ति, विकल्प विषयाः, विचार विषयाः ये अर्थाः सन्ति, तो विकल्प शब्देन विचार विषयः अर्थः ग्रहीतुं शक्यते। विचारः प्रकल्पनम् अस्ति, प्रकृष्टं प्रकर्षेण कल्पनं, तस्य चिन्तनं विचारः, अर्थानां विचारः प्रकल्पना वर्तते। अत्र भवति स्वस्याः अलङ्कारस्य, अलङ्कारग्रन्थस्य ये सन्ति विकल्पाः, विचाराः, विचार्यमानाः अर्थाः, तेषां प्रकल्पने इति अर्थः भवति। अलङ्कार शब्दस्य यदा अर्थः क्रियते आभूषणं, तर्हि भवति स्वस्य अलङ्काराणां। यः वर्तते विकल्पः, अत्र विकल्प शब्दस्य अर्थः अपरः भविष्यति विन्यासः। समुचिते स्थाने निवेशः। यथा नूपुरं भवति चरणस्य भूषणं। नूपुरं पायल इति उच्यते हिंदी भाषायां। तस्य स्थानं किम् अस्ति? पादः वर्तते, चरणः वर्तते। तो नूपुरस्य चरणे न्यासः यः वर्तते,
स एव वर्तते नूपुररूपस्य अलङ्कारस्य विकल्पः। तो कः अलङ्कारः कुत्र धारणीयः, कस्य अलङ्कारस्य विन्यासः कुत्र करणीयः, तस्य प्रकल्पने तस्य विचारे इति अर्थः भवति। वेत्ति विदधातु अस्ति, विदज्ञाने लट् लकारस्य प्रथमपुरुषस्य एकवचनं वर्तते। वेत्ति अस्य अर्थः वर्तते जानाति, जानता है। कथम इति अव्ययम्, केन प्रकारेण इत्यर्थः भवति। अवद्यम्, अवद्य शब्दस्य अर्थः वर्तते अत्र दोषः। निन्द्यः निन्दनीयः भवति दोषः एव। अवद्य शब्दः अत्र द्वितीयान्तं वर्तते। एवं पदानाम् अर्थः भवद्भिः ज्ञातः। पदार्थः अपि यथा संभवम् अत्र ज्ञातः भवद्भिः। इदानीं वाक्यार्थं विचारयामः। अस्य पद्यस्य, अस्य पद्यरूपस्य वाक्यस्य अर्थः कः वर्तते। तर्हि पूर्वं खण्डान्वयरीत्या चलामः। खण्डान्वये किं भवति, क्रियापदं पूर्वं गृह्यते। अतः वेत्ति, जानाति कर्तृवाच्यं वर्तते, अतः कर्ता भविष्यति प्रथमाया एकवचने। तो का जानाति, कह जानाति, किम जानाति, तो उत्तरम अत्र वर्तते धीः, बुद्धिः। धीः इति कर्तृपदं वर्तते। बुद्धिः वेत्ति, बुद्धिः जानाति। कथम इति क्रियाविशेषणं वर्तते। तो कथम जानाति, बुद्धिः कथम इव जानाति, बुद्धिः केन प्रकारेण जानाति। वेत्ति किम, तर्हि कर्म वर्तते अवद्यम, दोषम। तो प्रधान वाक्यार्थ वर्तते धीः बुद्धिः अवद्यम दोषम कथम जानाति, कथम वेत्ति। धीः इति कर्तृपदम् अस्ति, तस्य विशेषणं वर्तते अत्र द्वयं, द्वे विशेषणे स्तः। प्रथमं विशेषणं वर्तते समुद्यता, सम्यक उद्यता, सप्रयत्ना, तत्परा वर्तते। समुद्यता तत्परा अस्ति, प्रवृत्ता अस्ति। कीदृशी धीः, तो प्रवृत्ता, समुद्यता, सम्यक उद्यता। किमर्थम उद्यता, तो अभिसर्तुम, प्राप्तुम। किम प्राप्तुम, तर्हि यशः, कीर्तिं प्राप्तुम। यशः प्राप्तुम समुद्यता वर्तते। समुद्यता इत्यत्र इति या क्रिया वर्तते तस्याः विशेषणम् अस्ति अतर्कित सहसा।
त अतर्कितं विचारं विनैव प्रवृत्ता वर्तते बुद्धिः। किं कर्तुं? तो यशः अभिसर्तुं, यशः प्राप्तुं। तो यशः अभिसर्तुं प्राप्तुं सहसा समुद्यता धीः। पुनः कीदृशी धीः अस्ति, बुद्धिः अस्ति? तो अदृष्ट दर्पणा, न दृष्टः दर्पणः। हृदय दर्पण नामकः ग्रंथः यया सा धीः। कस्य धीः? तो मम, मम शब्देन, मम शब्दस्य अर्थः हाँ सम्यक् उच्यते भवद्भिः। मम महिमभट्टस्य, तो मम महिमभट्टस्य धीः। अत्र आचार्यः मम्मट आचार्यः महिमभट्टः एव वदति। किं वदति? यशः कीर्तिम् अभिसर्तुं प्राप्तुं सहसा समुद्यता, विचारम अकृत्वैव समुद्यता अदृष्टदर्पणा हृदय दर्पण ग्रंथः यस्याः विषयः न जातः सा हृदय दर्पण ग्रंथः वर्तते भट्टनायकस्य, यत्र ध्वनि सिद्धान्तस्य खंडनं वर्तते। अतः अदृष्ट दर्पणा। मम धीः अवद्यं दोषं कथम व्यक्ति, अर्थात केनापि कारणेन काकु वर्तते। कथम वेत्ति, प्रश्नः अस्ति। कथम वेत्ति अर्थात कथमपि ज्ञातुं न शक्नोति। अवद्यं दोषं, कुत्र दोषं? तत्र अस्ति स्वालंकार विकल्प प्रकल्पने। स्वशब्देन अत्र बुद्धिः ग्राह्या। यथा उच्यते रामः स्वगृहं गच्छति, तो अत्र स्वशब्देन रामः गृह्यते, कर्ता गृह्यते प्रधान रूपेण। स्वसर्वनाम अस्ति, तत्सर्वनाम प्रधान रूपेण सामान्य रूपेण प्रधानस्य अर्थस्य बोधकं भवति, परामर्शकम्। सीता गृहं गच्छति, अत्र स्वशब्देन सीता ग्राह्या। अत्र कर्त्री वर्तते धीः, और तत्र स्वशब्दः प्रयुक्तः, अतः स्वशब्देन धीः ग्राह्या। तो स्वस्याः आत्मनः अलंकारः, अलंकार ग्रंथः, व्यक्ति विवेक नामकः अलंकार ग्रंथः। तस्य व्यक्ति विवेक नामकस्य अलंकार ग्रंथस्य अलंकारस्य ये विकल्पाः सन्ति, ये विचाराः सन्ति, विचार्यमाणाः अर्थाः सन्ति, तेषां प्रकल्पने, तेषां प्रकल्पने जनने दोषं कथं वेत्ति। अपरः विग्रहः कृतः वर्तते, स्वस्याः अलंकारः स्वालंकारः। तर्हि स्वालंकारे
अर्थात व्यक्ति विवेके यह दोषः संभावितः वर्तते तम दोषं कथम अवैति व्यक्ति जानाति। और विकल्प प्रकल्पन है। ध्वनिकारं प्रति ये विकल्पाः सन्ति, विचाराः सन्ति, अर्थाः सन्ति, तेषां प्रकल्पने कथम इव दोषम अवैति, अर्थात कथमपि न जानाति। तो दंडान्वयः एकदा द्रष्टव्यः। यशः अभिसर्तुं सहसा समुद्यता अदृष्टदर्पणा मम धीः स्वालंकार विकल्प प्रकल्पने अवद्यम दोषम कथम इव वेत्ति कथम जानाति। अत्र व्यक्ति विवेककारः कथयति यत् मम व्यक्ति विवेक ग्रंथे दोषाः भवितुम् अर्हन्ति। कथम कि व्यक्ति विवेके ये विचाराः विकल्पाः मया रचिताः सन्ति तत्र स्वबुद्धिः एव सहायिका वर्तते। यदि मया पूर्वं हृदय दर्पण नामकः ग्रंथः दृष्टः भवेत् तदा ध्वनि सिद्धांत खंडने काचन नूतना दृष्टिः लब्धा भवेत्, किंतु दुर्भाग्यवशात् हृदय दर्पण ग्रंथः मया न लब्धः। पुनः यशः शीघ्रं प्राप्तुं त्वरापि वर्तते, अतः विशेष विचारकरणस्य अवसरोऽपि न लब्धः। अतः यत्र दोषाः भवितुम् अर्हति। महिम भट्ट कहना चाहते हैं कि व्यक्ति विवेक में दोषों की संभावना है, क्योंकि मैं थोड़ा उतावला होकर के यश पाने के लिए शीघ्र व्यक्ति विवेक लिखने लगा। प्रयास किया कि व्यक्ति विवेक में जो विकल्प विचार हैं, जो विकल्प प्रकल्पित हैं, उनमें सहायक कोई कुछ मिले, लेकिन सहायक कुछ मिला नहीं। सुना था कि भट्टनायक ने ध्वनि सिद्धांत के खंडन में हृदय दर्पण नामक ग्रंथ लिखा था, लेकिन वो ग्रंथ मुझे प्राप्त नहीं हुआ। एतदेव वक्तुम् अत्र इच्छति। अत्र वक्तव्यं वर्तते यत् अहं हृदय दर्पणं न दृष्टवान्, अहमेव यशः प्राप्तुं सहसा उद्यतः, अहमेव स्वालंकार विकल्प प्रकल्पने अवद्यम कथम जानीयाम, किंतु तथा न कृतम। अत्र लोकोत्तरता अस्मिन् श्लोके कृता। तो महिम भट्टः अत्र वेदन क्रियायाः कर्तृत्वेन न उक्तः, अपितु बुद्धिः या वर्तते धीः सा एव कर्तृत्वेन अत्र उपात्ता। अतः वक्रोक्ति दृष्ट्या कारक वैचित्र्यं वर्तते। धीः भवति साधनम कि अहम धिया
विचारयामि इति सामान्येन उच्यते। व्यवहारे अयमेव शब्दः प्रयुज्यते, अहं धिया विचारयामि। किन्तु वक्रोक्तिः यदा भवति तदा उच्यते धीः विचारयति, बुद्धिः विचारयति मम। तो धीः तु जड़ा वर्तते, तस्यां जडायामेव धी कर्तृत्वम् आपादितम्। किंच महिमभट्टः अग्रे प्रतिपादयिष्यति यत् शैवागमानुसारेण सर्वं शिवमयम्, अतः धीः अपि शिवस्वरूपिणी वर्तते, चेतना वर्तते, अतः तत्रापि कर्तृत्वं संभवति इति अग्रे स्वयं भवन्तः द्रक्ष्यन्ति। तो अत्र व्यक्ति का व्यक्ति धीः व्यक्ति, कीदृशी धीः व्यक्ति समुद्यता धीः। किमर्थम समुद्यता, तो अभिसर्तुम। किम अभिसर्तुम, यशः। कथम समुद्यता, तो सहसा अतर्कितम विचारम विना एव। तो विचारम विना एव यदि कश्चित् ग्रंथः लिख्यते तदा तत्र दोषस्य संभावना स्वाभाविकी अस्ति, तदेव उच्यते अत्र धीः किं न वेत्ति अवद्यम। कुत्र अवद्यम, तो स्वालंकार विकल्प प्रकल्पने। स्वालंकारः अलंकार ग्रंथः ज वर्तते व्यक्ति विवेकः तस्मिन्, और विकल्प प्रकल्पने ध्वनिकारं प्रति विचाराणां कल्पने। यह दोषः तम कथम जानाति। तो स्वालंकार विकल्प प्रकल्पने यत्र द्विधा समासः कर्तव्यः। स्वालंकारश्च विकल्प प्रकल्पनं च, तयोः समाहारः स्वालंकार विकल्प प्रकल्पनम। तर्हि अर्थः भवति स्वालंकारे और विकल्प प्रकल्पने च ध्वनिकारं प्रति विकल्प प्रकल्पने च कथम अवद्यम वेत्ति जानाति। अत्र द्वितीयः विग्रहः वर्तते स्वालंकारस्य व्यक्तिविवेकग्रन्थस्य विकल्पानां प्रकल्पने एवं विग्रहः कर्तव्यः। अत्र भवद्भिः दृष्टं धीः इति विशेष्य पदं वर्तते। तस्य विशेषणानि सन्ति। यशः अभिसर्तुं सहसा समुद्यता अदृष्टदर्पणा। विशेष्यवाचकस्य धीः इति पदस्य एक एव अर्थः वर्तते बुद्धिः। किन्तु धीः बुद्धौ स्त्रीत्वं वर्तते। एवं च धियः विशेषणं यदस्ति तत्र श्लेषः वर्तते। श्लेषः भवति यत्र एकस्य शब्दस्य द्वौ अर्थौ त्रयो वा अर्थाः अधिकाः अपि अर्थाः गृह्यन्ते। तत्र स्त्रीत्ववशात् बुद्धौ अभिसारिका याः व्यवहारः प्रतीयते कि बुद्धिः जा वर्तते सा अस्ति अभिसारिका। यथा अभिसारिका किं करोति, सापि सहसा उद्यता भवति। किं कर्तुम्, अभिसर्तुं। प्रियं प्रति गमनाय त्वरायुक्ता भवति। अतः बिना विचारं कृत्वा एव कि कः मां पश्येत्, किं भवेत् मार्गे इत्यादि न विचारयति।
स्वकीयं कुलं स्वमर्यादां च सर्वं त्यक्त्वा रागातिवशात् झटिति प्रवृत्ता भवति अभिशर्तुम्। तो प्रियं प्रति गंतुम। रात्रौ रात्रौ व्यभिचारिका प्रच्छन्ना भूत्वा नायिका प्रच्छन्नं कामुकं प्रति नायकं प्रति गच्छति। तो अभिचारिका नायिका बिना विचारम एव कृत्वा गच्छति। सहसा अथवा हसः वर्तते हास्यं तेन सहिता सहसा अंतः आनंद संयुक्ता इत्यपि अर्थः भवितुम् अर्हति। किंतु आनंदमग्ना सा वर्तते सा, अतः बिना विचारं कृत्वैव अभिसर्तुं सा प्रस्तुता भवति समुद्यता। अभिसारे त्वरा वर्तते, शीघ्रता वर्तते। प्रियसंगमस्य प्रगाढ़ा अनिवार्या उत्कंठा वर्तते। अतः एवं स्वभावः भवति यत् काचिदपि नायिका दर्पणे स्वमुखं दृष्ट्वा स्वसौन्दर्यं वर्धयित्वा एव आत्मानम् अलंकृत्य एव स्वप्रियतमं प्रति गच्छति। किंतु रागातिवशेन सा अभिसारिका दर्पणम् अपि न दृष्टवती। तो न दृष्टः दर्पणः आदर्शः यया सा, यतो हि अभिसारे त्वरा वर्तते। तो अदृष्ट दर्पण तस्सा अभिसारिका रागातिशयेन न जानाति कि यत् कस्य अलंकारस्य विन्यासः कुत्र कर्तव्यः। यदि कज्जलबिन्दुः ललाट मध्ये कर्तव्यः, किंतु सा रागातिशयेन झटिति कपोले एव कज्जलबिन्दुं कृत्वा गच्छति। हारः गले स्थापनीयः, वक्षसि स्थापनीयः, किंतु हारः नूपुरस्य स्थाने बद्ध्वा नूपुरं च कंगनवत् धृत्वा गच्छति। तो अलंकाराणाम् अयथास्थाने निवेशे यह दोषः भवति, तं दोषं कथं जानाति। तो स्वस्याः अलंकाराणां हार नूपुर कज्जलादीनां ये विकल्पाः सन्ति, विन्यासाः स्थापनं वर्तते, तेषां स्थापनानां प्रकल्पने स्वकीयम् अवद्यं दोषं कथं जानाति, अर्थात दोषं न जानाति। एवं अत्र महिमभट्टस्य बुद्धौ अभिसारिकायाः व्यवहारः व्यज्यते श्लिष्टविशेषणप्रयोगेन तथा च स्त्रीत्वरूपलिङ्गस्य सामान्येन। तो यत्र श्लिष्टविशेषणमहिम्ना समानलिङ्गमहिम्ना प्रस्तुते अप्रस्तुतव्यवहारस्य प्रतीतिः भवति, तत्र भवति कः अलङ्कारः? सम्यक् उच्यते समासोक्तिः अलङ्कारः। साहित्यदर्पणे उक्तं न, समासोक्तिः समयर्यत्र कार्यलिङ्गविशेषणैः व्यवहारसमारोपः प्रस्तुते अन्यस्य वस्तुनः। अत्र प्रस्तुता वर्तते
महिम भट्टस्य बुद्धि, महिम भट्ट की बुद्धि ही यहाँ प्रस्तुत अथवा प्राकरणिक है, और उस प्राकरणिक बुद्धि में व्यभिचारिका के व्यवहार की प्रतीति यहाँ होती है, क्योंकि व्यभिचारिका अत्यधिक प्रेम के चलते प्रियतम के आने की, मिलने की बात सुनकर तुरंत चल पड़ती है, उद्यत हो जाती है। वो दर्पण भी नहीं देख पाती कि उसके मुख कैसे हैं। जिस किसी प्रकार से किसी सब अलंकार को, जहाँ अलंकारों को धारण करना चाहिए वहाँ न करके दूसरे स्थान में कर देती। काजल की बिंदु लाट में लगाना चाहिए, उसको कपोल में लगा करके चल देती है। हार है वो पैर में बांध देती है, नूपुर को हाथ में बांध लेती है। तो अयथा स्थान विन्यास जो हुआ सो अपने अलंकारों का विकल्प प्रकल्पना हुई, उसमें जो दोष आएंगे वो कैसे समझ सकती है, नहीं समझ सकती है। तो एवं श्लिष्ट विशेषणस्य महिम्ना महिम भट्टस्य धियि बुद्धौ अभिसारिका व्यवहारस्य प्रतीति ही भवति। अतः अत्र समासोक्ति अलंकारः वर्तते, किंतु भवद्भिः एतद् विचारणीयम्। एवं कथं महिम भट्टेन कृतं कि स्वकीया बुद्धि ही अभिसारिका वर्तते इति कथम उक्तम स्वयमेव इति विचारणीयम्। तत्र वाच्य रूपः यः अर्थः वर्तते तेन महिम भट्टस्य अत्र यथार्थवादित्वं सिद्ध्यति कि व्यक्ति विवेकः दोषः भवितुम् अर्हति। कश्चिदपि ग्रंथकर्ता कथयति कि अत्र मया अस्य ग्रंथस्य रचनायाः पूर्वम् इमे इमे ग्रंथाः पठनीयाः आसन्, किन्तु दुर्भाग्यवशात् ते ग्रंथाः न लब्धाः। अतः स्वबुद्धिबलेनैव अत्र विचारयामि। तो महिम भट्टस्य धीः एव अत्र व्यक्ति विवेकस्य कारणम्। सर्वे उत्प्रेक्षिताः पदार्थाः प्रायेण व्यक्ति विवेके महिम भट्टस्यैव धियः सामर्थ्येन सिद्धाः सन्ति। तर्हि यशो भी यशसः प्राप्तये अत्र त्वरा वर्तते। हृदय दर्पणादीनां ग्रंथानाम् अवलोकनं न कृतम्, अतः व्यक्ति विवेके दोषस्य संभावना अस्ति इति समासेन वक्तुम् इच्छति महिम भट्टः। पुनः प्रश्नः कर्तव्यः, स्वालंकार विकल्प प्रकल्पने इति पदस्य अर्थद्वयं लिखत। अदृष्ट दर्पणा इति पदस्य द्वौ अर्थौ कौ। अस्मिन् पद्ये कः अलंकारः, कस्य धीः अवद्यं न वेत्ति। तो महिम भट्टस्य धीः अवद्यं न वेत्ति। एवं अनेके प्रश्नाः भवद्भिः यत्र निर्मातव्याः दर्शनीयाश्च। विकल्प शब्दस्य कः अर्थः, दर्शन प्रसिद्धः अर्थः कः वर्तते। अभिसारिका पक्षे विकल्प शब्दस्य कः अर्थः विन्यास रूपः अस्ति अथवा नास्ति। अन्ते श्लोकः पुनः उच्चारणीयः। सहसा यशोभिसर्तुं
समुद्यता दृष्टदर्पणा ममधिः स्वालङ्कारविकल्प प्रकल्पने वेत्ति कथमिवावद्यम्। अस्तु, अद्य चतुर्थः श्लोकः भवद्भिः अधीतः। एवम् अद्य अयमेव केवलः श्लोकः।